ఓం బృహస్పతే అతియదుర్యోరుహాద్యమద్విభాదికృతవజ్జనేషు యద్దేదయచ్చపసర్త ప్రజాతత తస్మాసు ద్రవిణంతే చిత్రం. ఓం ఆబ్జాజస్వసమేతదే విశ్వతస్వామవృష్టిగం భవాబాజస్య సంగతే అప్సు మే సోమో అబ్రవేదందర్విశ్వాని భేషజా అగ్నించ విశ్వశంభువామశ్చ విశ్వభేషదీ గౌరీపి మాయసరిదాని దక్షత్యేకపదీ ద్విపదీ సా చతుష్పదీ అష్టాపదీ నవపదీ భూషే సహస్రాక్షరా పరమే వ్యోమన్. ఓం ప్రజాపతే రోహిణీ వేదుపత్నీ విశ్వరూపా బృహతే చిత్రమానో సానో యజ్ఞస్య సుపితే తథాతు యథా దేవేమ శరదస్య వీరాః రోహిణీ దేవ్యుతగాత్ పురస్తాద్ విశ్వరూపాణి ప్రతిమోదమానా ప్రజాపతిగం అభిషా వర్ధయంతి ప్రియా దేవానాముపజాతు యజ్ఞం. ఓం ఆయాతు దేవస్య వితోపజాతు హిరణ్యయేన సుకృతారథేన పారహస్తకం సుభగం విద్మనాపసం ప్రయచ్చంతం పపురం పుణ్యవచ్చ హస్తః ప్రయచ్చత్వమృతం వసీయ దక్షిణేన ప్రతిగృహ్ణీమ ఏనత్ దాతారవత్యస పితా విజేయ యో నో హస్తాయ ప్రసవాతి యజ్ఞం. ఓం శృణ్వంతి శ్రోణామృతస్య గోపాం పుణ్యావస్యాపశృణామి వాచం మహేం దేవీం విష్ణుపత్నీమ శౌర్యాం పృథిదేవేనాగం అభిషాజావః త్రేతా విష్ణుర్గాజో విచక్రమే మహేం దివం పృథివీమంతరిక్షం తచ్ఛ్రోణైతి శ్రవ ఇచ్ఛమానా పుణ్యశ్లోకం జలమానాయ కృణ్వతి. ఓం నమో హిరణ్యవాహవే హిరణ్యవర్ణాయ హిరణ్యరూపాయ హిరణ్యపతయేంబికాపతయ ఉమాపతయే పశుపతయే నమో నమః. అర్ధకం సత్యం పరం బ్రహ్మ పురుషం కృష్ణపింగళం ఊర్ధరేతం విరూపాక్షం విశ్వరూపాయ నమో నమః. సర్వోపై రుద్రస్తస్మై రుద్రాయ నమో అస్తు పురుషోపై రుద్రస్సన్మహో నమో నమః. విశ్వం భూతం భువనం చిత్రం బహుధా జాతం జాయమానం జగద్ సర్వోజ్ఞేష రుద్రస్తస్మై రుద్రాయ నమో అస్తు కర్తృద్రాయ ప్రచేతసే మే విష్ణవాయ సంజసే భోజేమ సంతమకం హృదే సర్వోజ్ఞేష రుద్రస్తస్మై రుద్రాయ నమో అస్తు యస్య వేకింగగ్నిహోత్రావణే భవతి ప్రత్యేవాస్యాహుదయస్తిష్ఠంతి సో ప్రతిష్ఠిత్యై వృష్ణపాజ ఇది పంచ అదర్దేవాగం ధర్మావృష్కా పితరోసురాస్తేషాగం సర్వభూతానాం మాతా వేదినీ మాతా భీసా పిత్రీ గాయత్రీ జగద్గుర్వీ పృథ్వీ బహుళా విశ్వా భూతాగతమాకాయా సా సత్యే జగదేతి వసిష్ఠః आपो वार्यकं सर्वं विश्वभूतान्यापः प्राणावा आपः पशव आपो नवापो पृथवापः सम्राडापो विराडापः स्वराडापश्चन्द्रागस्यापो ज्योतिगुष्यापो तेजोगुष्यापः सत्यमापः सर्वा देवता आपो भूद्भुवस्य परापोम् आपः पुरन्तु पृथिवी पूता पुनातु माम् पुरन्तु ब्रह्मणस्पतिर्ब्रह्म पूता पुनातु माम् यदुच्छष्टमभो किं यद्वादुश्चरितम् सर्वं पुरन्तु मापो सदाञ्च प्रतिग्रहग्रस्वाहा अग्निश्च मामन्युश्च मन्यपदेश्च मन्युकृतेभ्यः पापेभ्यो रक्षन्ताम् यदन्नापापकारिषम् मनसा वाचा हस्ताभ्याम् पद्भ्यामुदरेण शिष्टा आहस्तदवलुम्बतु यत्किञ्चिदुरितम् मयि इदमहम् माममृतयोरो सत्ये ज्योतिषिजो स्वाहा सूर्यश्च मामन्युश्च मन्यपदेश्च मन्युकृतेभ्यः पापेभ्यो रक्षन्ताम् यद्रात्र्या पापमकारिषम् मनसा वाचा हस्ताभ्याम् पद्भ्यामुदरेण शिष्टा रात्रिस्तदवलुम्बतु यत्किञ्चिदुरितम् मयि इदमहम् माममृतयोरो सूर्ये ज्योतिषिजोऽमि स्वाहा. ओम मानव हि गुंसीश्चादुर्वेदोकामस्त्वं पुरुषं जगत् अभिप्रदग्नागैः श्रिया मा परिपातया सम्राजं च विराजं च विश्वेर्यातनो गृहे लक्ष्मीराष्ट्रस्यजामुखे तया भासं सुजामति. सन्ततश्रेयस्सो समस्तमङ्गलानि भवन्तु नित्यश्रेयस्सो नित्यमङ्गलानि भवन्तु. महाकाली महालक्ष्मी महासरस्वती स्वरूपा श्रीचण्डीपराम्बिका देव्यै नमः. कर्पूरनीराजनेन्द्रजाम नीराजनानन्तरं पुष्पार्घ्यं समर्पयामि नमस्करोमि. ॐ संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्जनिष्पदे. ॐ शान्तिः शान्तिः शान्तिः. ॐ बृहस्पते अतिगतर्यो अर्हाद्यमद्विभादिकृतमज्जनेषु यद्देदयच्छवसर्त प्रजातत तस्मासु द्रविणन्ते चित्रम्. ॐ आसत्ये नरसावर्तमानो निवेशयन्तमृतं मर्त्यं च
हिरण्यजेन सवितारथेन देवो याति भुवना विपश्यन् अग्निम् दूतम् वृणीमहे होतारम् निष्प्रवेदसम् अस्य यज्ञस्य सुक्रतुम् कर्तृद्राय प्रचेतसे मीढुष्टमाय तम्यसे वोचे वसन्तमगुम् हृदे ॐ अग्निर्नः पातु कृत्तिकाः नक्षत्रम् देवमिन्द्रियम् इदमासाम् विचक्षणम् अमिरासञ्जुहोदन यस्य भान्तिरश्मजो यस्य केतवः यस्यैवा विश्वा भुवनानि सर्वा सकृत्तिकाभिरपि संवसानः अग्निर्नो देवस्य विदे दधातु ॐ श्रेष्ठो देवानाम् भगवो भगासि तत्पाविदुः फल्गुनेस्तस्य वित्तात् अस्मभ्यम् क्षत्रमजनकम् सुवीर्यम् गोहरश्वपदुपसंवदेह भगवो दाता भगैत्प्रदाता भगो देवे फल्गुनेरादिदेश भगस्येत्तम् प्रसवङ्गमेम यत्र देवैः सतमादम् वदेम ॐ तन्नो विश्वे उपशृण्वन्तु देवाः रथशाढारपि सञ्जन्तु यज्ञम् तन्नक्षत्रम् पृथताम् पशुभ्यः वृषर्वृष्टिर्यजमानाय कल्पताम् शुभ्राः कन्यादिपदे सुश्रेषतः कर्मकृतस्य कृतो वीर्यावतीः विश्वान् देवानहविषा वर्धयन्ति अषाढाः काममुपजान्तु यज्ञम् ओमित्येकाक्षरम् ब्रह्मा अग्निर्देवता ब्रह्म इत्यार्षम् गायत्रम् छन्दम् परमात्मम् स्वरूपम् सायुज्यम् विनियोगम् आयातु वरदा देवी अक्षरम् ब्रह्म संविदम् गायत्री छन्दसाम् मातेदम् ब्रह्म उषस्तमे यद्बन्धात् कुरुते पापम् तदन्धात् प्रतिमुच्यते यद्रात्र्यात् कुरुते पापम् तत्रात्र्यात् प्रतिमुच्यते सर्ववर्णे महादेवी सन्ध्याविद्ये सरस्वती ओजोऽसि सहोऽसि परमसि भ्राजोऽसि देवानाम् ब्राह्मणामासि विश्वमसि विश्वायुः सर्वमसि सर्वायुरभिभूरोऽहम् गायत्रीमावाहयामि सावित्रीमावाहयामि सरस्वतीमावाहयामि छन्दर्षीरावाहयामि श्रियमावाहयामि गायत्र्या गायत्री छन्दो विश्वामित्रऋषिः सविता देवता अग्निर्मुखम् ब्रह्माष्टरोहदे गोरुद्रशिखा पृथिवीजोनि प्राणापानव्यानोदानसमानाः प्राणा श्वेतवर्णा साङ्ख्यायन सगोत्रा गायत्री चतुर्विंशत्यक्षरा त्रिपदा पञ्चलेरुषोपनजने विनियोग ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ दपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापो ज्योतिरसोऽमृतम् ब्रह्म भूर्भुवस्सु वरोम् उत्तमे शिखरे जाते भूम्याम् पर्वतमूर्धनि ब्राह्मणेभ्योऽभ्यनुज्ञाता गच्छतेऽपि यथा सुखम् सुजामया वरदा वेदमाता प्रचोदयन्ती भवनेऽद्विजाता आदिपृथिव्याम् द्रविणम् ब्रह्मवर्चसम् मह्यम् दत्त्वा प्रजातुम् ब्रह्मलोकम् सूर्यादित्योऽप्रभातात्यक्षरम् मधुक्षरन्ति तत्रसम् सत्यम् वै तत्र समापो ज्योतिरसोऽमृतम् ब्रह्म भूर्भुवस्सु वरोम् ब्रह्ममेतु माम् मधुमेतु माम् ब्रह्ममेव मधुमेतु माम् यास्ते सोम प्रजावत्सोऽभिसो अहम् दुष्स्वप्नहम् दुरुषः यास्ते सोम प्राणागस्ताञ्जुहोमि दृशपर्णमजातम् ब्राह्मणाय दद्यात् ब्रह्महत्याम् वा एते घ्नन्ति ये ब्राह्मणास्त्रिशपर्णम् पठन्ति ते सोमम् प्राप्नुवन्ति आसहस्रात् पङ्क्तिम् पुनन्ति ॐ ब्रह्ममेधया मधुमेधया ब्रह्ममेव मधुमेधया अद्यानो देवदविद प्रजावत्साभिः सौभगम् दुष्टप्रियगोऽसुव विश्वानि देवदविदर्दुरितानि बलासुव यद्भद्रम् तन्म आसुव मधुपातारदायते मधुक्षरन्ति सिन्धवः माधीर्नः सन्तोषधीः मधुरक्तमदोषध मधुमत्पार्थ्यवकम् व्रजः मधुदेवरस्वरः पिता मधुमान्नो वनस्पतिर्मधुमागमस्तु सूर्यः माधीर्गावो भवन्तुनः य इमम् त्रिषु पर्णमयाजलम् ब्राह्मणाय दद्यात् भ्रूणात्याम् वा एते घ्नन्ति ये ब्राह्मणास्त्रिशपर्णम् पठन्ति ते सोमम् प्राप्नुवन्ति आसहस्रात् पङ्क्तिम् पुनन्ति ॐ ब्रह्ममेधवा मधुमेधवा ब्रह्ममेव मधुमेधवा ब्रह्मा देवानाम् पदवीः कवीनाम् ऋषर्विप्राणाम् महिषो मृगाणाम् शेनो गृध्राणागस्वति निर्मलानागुम् सोमपवित्रवर्ग्येतरे बन्नो अगुम् सश्वतिषद्वसरन्तरिक्षसद्भूता वेदिषदतिथिर्तुरोणसद ऋषत्पारसद्यो वसुदब्जा गोचारतजारद्रजारतम् बृहत् ऋचेत्वा ऋचेत्वा समित्स्रवन्ति सरितो नथेना अन्तरहृदा मनसा पूजमानाः हृदस्कधारा अभिचाकशीवि हिरण्यजो वेदसो मध्यासाम् तस्मिन् सुवर्णोपधिकृत्कुलाये भजन्नास्ते मधुदेवताभ्यः
तस्यासते हरयस्रत्ततीरे स्पृथाद्वहाना अमृतस्कधारा जयिदन्द्रुषपर्णमयाशितं ब्राह्मणाय दद्यात् वीरहत्यां वा एते घ्नन्ति ये ब्राह्मणास्तु पर्णं पठन्ति तेषां प्राप्नुवन्ति आसहस्रात् पङ्क्तिं पुनन्ति ॐ मेधा देवी दुषमाणादनागात् विश्वाचे भद्रासु मनस्कमाना त्वया दुष्टानिदमानादुरुक्तान् भगवदेव विदुषे स्वीराः त्वया दुष्टर्षिर्भवति देवत्वया ब्रह्मागतश्रीर्दत्वया त्वया दुष्टश्चित्रं विन्दते वसदानो जुषस्वाद्रिविणो रमेथे मेधां इन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विना प्रभावाहतां पुष्करस्रजात् अप्सरासु जया मेधा गन्धर्वेषु जयन्मनः दैवीं मेधा सरस्वती सामां मेधा सुरभिर्जुषदागस्वाहा नामां मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगती जगम्यात् ऊर्जस्त्रेवै सा बिम्बमाना सामां मेधा सुप्रतीकाजुषन्ता मयि मेधां मयि प्रजां मयि यज्ञस्तेनो दधातु मयि मेधां मयि प्रजां मयि इन्द्रयं दधातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो दधातु धूपमाघ्रापयामि दीपन्द्रजामि धूपदीपानन्तरं धूपमाघ्रापयामि दीपन्द्रजामि धूपदीपानन्तरं शुद्धाचमनन्दपयामि नैवेद्यो अम्बोर्भवस्य महातत्सवितर्परेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं वर्तयामि प्रजामि महाकाली महालक्ष्मी महासरस्वती स्वरूपश्रीचण्डीपराम्बिका देव्यै नमः वाराधिपति बृहस्पतिग्रहदेवताभ्यो नमः कदलीफलानि निवेदयामि अमृतमस्तमृतोपस्तरणपति ॐ रणाज स्वाहा ॐ अपानाज स्वाहा ॐ यानाज स्वाहा ॐ उदानाज स्वाहा ॐ समानाज स्वाहा मध्यमध्यपानीं समर्पयामि अमृतावधानपतित्राबन्धमप्यामि हस्तो प्रक्षालयामि पादो प्रक्षालयामि शुद्धाचमनीयं समर्पयामि भोगे बलैश्च कर्पूरैर्नागवल्लीदलैर्जितं मुक्ताचूर्णेन संयुक्तं ताम्बूलं प्रतिगृह्यता महाकाली महालक्ष्मी महासरस्वती स्वरूप श्रीचण्डीपराम्बिका देव्यै नमः मुखसद्यर्थं ताम्बूलं समर्पयामि ताम्बूलचरणानन्तरं शुद्धाचमनीयं समर्पयामि उद्दीप्यस्वजातवेदो भग्रन्निरृतिम्भः पशोगुश्रमश्यमावहतीवनश्चोदृश हिरण्यपात्रं वधः पूर्णं ददाति असंयोसादीति एकदा ब्रह्मणोपहरति एकदैव यजमानायुस्तेजो दधाति महाकाली महालक्ष्मी महासरस्वती स्वरूप श्रीचण्डीपराम्बिका देव्यै नमः आनन्दकर्पूर सुन्दर मङ्गल दिव्य तेजो नीराजनं दर्शयामि नीराजनानन्तरं पुष्पार्घ्यं समर्पयामि ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः मन्त्रपुष्पम् ॐ जातवेदसे सनवामसोमभराति जतो निदहाति वेदः सरः परिषदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः कामग्निवर्णान् तपसाज्वलन्तीं वैरोचनीं कर्मफले सुजुष्टाम् दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं वारजानं यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ऊश्च पृथ्वी बहुना न उर्वी भवातो कायतनयाजशय्यो विश्वानिनो दुर्गः जातवेदस्सिन्धन्ननापादुरितादिवर्षी अग्ने अत्रिवन्मनसा गृणानो अस्माकं बोध्यपिता तनूना तनाजितको सहमानमुग्रमग्निगोः वेम परमात् सधस्थात् सरः परिषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरिताद्यग्निः नोचिकमेड्य अध्वरेषु सदाच्चहो दानं यश्च सत्सि अग्ने तनुवं पिप्रजस्वास्मभ्यं च सौभगमायजस्वा गोभिर्जुष्टमजिजो निषक्कन्तवेन्द्रविष्णोरनुसञ्चरेम नागस्य पृष्ठमभिसंवसा नो वैष्णवेन् लोक इह मादयन्ता कात्याजनाय विद्महे कन्याकुमारि धीमहि नो दुर्गिः प्रचोदयात् देव्यै च विद्महे विष्णुपत्न्यै च धीमहि नो लक्ष्मीः प्रचोदयात् देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि नो
वाणी प्रचोदयात् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणे नमोऽस्तु ते वेदादौ स्वर प्रोक्तो वेदान्ते च प्रतिष्ठिता तस्य प्रकृतिरेनस्य यः परः स महेश्वरः महाकाली महालक्ष्मी महासरस्वती स्वरूप श्री चण्डीपराम्बिका देव्यै नमः वेदोक्त सुवर्ण दिव्य मंत्र पुष्पाञ्जलिं समर्पयामि भावनया प्रदक्षिण नमस्कारान् समर्पयामि साष्टांग नमस्कारान् समर्पयामि अपराध नमस्कारान् समर्पयामि अनेन अन्योन्य ब्राह्मण सहायेन महाशांति पूजनेन भगवती सर्वात्मका तत्फलं महाकाली महालक्ष्मी महासरस्वती स्वरूप श्री चण्डीपराम्बिका देवता सीता वाराधिपति बृहस्पति ग्रह देवतार्पणमस्तु ओम ओम गायत्री वासन्ते वासन्ते गायत्री गायत्री वासन्ते गायत्री गायत्री वासन्ते गायत्री गायत्री वासन्ते गायत्री वासन्ते गायत्री गायत्री वासन्ते वासन्ते गायत्री गायत्रं गायत्रं गायत्री वासन्ते वासन्ते गायत्री गायत्रं गायत्री गायत्रं गायत्रं गायत्री गायत्री गायत्रं गायत्रात् गायत्रात् गायत्रं गायत्री गायत्री गायत्रं गायत्रं गायत्रात् गायत्रात् गायत्रं गायत्रं गायत्रादु पाकुंशुर् पाकुंशुर् गायत्रात् गायत्रं गायत्रं गायत्रादु पाकुंशुः गायत्रात् पाकुंशुर् पाकुंशुर् गायत्रात् गायत्रात् पाकुंशुर् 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 गायत्रात् गायत्रात् पाकुंशुर् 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 त्रिवृत् पाकुंशुर् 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 त्रिवृत् पाकुंशुर् त्यपा अकुंशुः पाकुंशुर् त्रिवृत् पाकुंशुर् पाकुंशुर् त्रिवृत् पाकुंशुर् पाकुंशुर् त्रिवृत् पाकुंशुर् त्यपा अकुंशुः त्रिवृत् हरसन्तरकं रसन्तरं त्रिवृत् हरसन्तरं त्रिवृदेते त्रिवृत् हरसन्तरकं रसन्तरं त्रिवृत् हरसन्तरकं रसन्तराद्रसन्तराद्रसन्तरं त्रिवृत् हरसन्तरकं रसन्तराद् त्रिवृधाजेते त्रिवृतः रसन्तराद्रसन्तराद्रसन्तरकं रसन्तराद् वसिष्ठो वसिष्ठो रसन्तराद्रसन्तरकं रसन्तरकं वसिष्ठः रथमिति रथं रसन्तराद् वसिष्ठो वसिष्ठो रसन्तराद्रसन्तराद् वसिष्ठ ऋषिर्वसिष्ठो रसन्तराद्रसन्तराद् वसिष्ठ ऋषिः रसन्तरादिति रथं वसिष्ठ ऋषिर्वसिष्ठो वसिष्ठ ऋषिः प्रजापतिगृहीतया प्रजापतिगृहीतया ऋषिर्वसिष्ठो वसिष्ठ ऋषिः प्रजापतिगृहीतया प्रजापतिगृहीतया प्रजापतिगृहीतय ऋषिर्षि प्रजापतिगृहीतया त्वजा त्वजा प्रजापतिगृहीतय ऋषिर्षि प्रजापतिगृहीतया त्वजा प्रजापतिगृहीतया त्वजा त्वजा प्रजापतिगृहीतया प्रजापतिगृहीतया त्वजा प्राणं प्राणं त्वया प्रजापतिगृहीतया प्रजापतिगृहीतया त्वया प्राणं प्रजापतिगृहीतयेति प्रजापतिगृहीतया प्राणं प्राणं त्वया त्वया प्राणं गृह्णामि गृह्णामि प्राणं त्वया त्वया प्राणं गृह्णामि गृह्णामि प्राणं प्राणं गृह्णामि प्रजाभ्य प्रजाभ्यो गृह्णामि प्राणं प्राणं गृह्णामि प्रजाभ्य प्राणमिति प्राणं गृह्णामि प्रजाभ्य प्रजाभ्यो गृह्णामि गृह्णामि प्रजाभ्योऽयमजं प्रजाभ्यो गृह्णामि प्रजाभ्योऽयमजं प्रजाभ्यः प्रजाभ्योऽयं दक्षिणा दक्षिणायं प्रजाभ्योऽयं दक्षिणा प्रजाभ्यजिति प्राजाभ्यः दक्षिणा दक्षिणायमयं दक्षिणा विश्वकर्मा विश्वकर्मा दक्षिणायमयं दक्षिणा विश्वकर्मा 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 दक्षिणा दक्षिणा विश्वकर्मा तस्य तस्य विश्वकर्मा दक्षिणा दक्षिणा विश्वकर्मा तस्य विश्वकर्मा तस्य विश्वकर्मा विश्वकर्मा तस्य मनो मनस्तस्य विश्वकर्मा विश्वकर्मा तस्य मनः विश्वकर्मेति विश्वकर्मा तस्य मनो मनस्तस्य मनो वैश्वकर्मणं वैश्वकर्मणं मनस्तस्य तस्य मनो वैश्वकर्मणं मनो वैश्वकर्मणं वैश्वकर्मणं मनो मनो वैश्वकर्मणं ग्रीष्मो ग्रीष्मो वैश्वकर्मणं मनो मनो वैश्वकर्मणं ग्रीष्म वैश्वकर्मणं ग्रीष्म ग्रीष्मो वैश्वकर्मणं वैश्वकर्मणं ग्रीष्मो मानसो मानसो ग्रीष्मो वैश्वकर्मणं वैश्वकर्मणं ग्रीष्मो मानसः वैश्वकर्मणमिति वैश्वकर्मणं
त्र्यम्बकं यजामहेत्याह मृत्योर्मुक्षीयमामृतादिति भावयित्वा उत्किरन्ति भगस्य लीप्सन्ते मूले कृत्वा सजन्ति यथा जनञ्जते वसङ्करोति तादृगेव तत् एष ते रुद्रभागविद्याः अनवद्यै अप्रतीक्षमायन्ति अवः परिषिञ्चति रुद्रस्यान्तरहेत्यै प्रभाएते स्माल्लोकाच्यवन्दे ये त्र्यम्बकैश्चरन्ति आदित्यं चरं वरेत्य निर्वपति इयं वादे अस्यामेव प्रतिष्ठन्ति हरि ओम् సుదీర్ఘకాలం పాటు 97 రోజుల పాటు కొనసాగేటువంటి బృహత్తరమైనటువంటి కార్యక్రమంలో భాగంగా 49వ రోజున వారాధిపతి బృహస్పతి ఈనాటి కార్యక్రమం ఇక్కడితో పూర్తయింది. తిరిగి రేపటి 50వ కార్యక్రమానికి స్వాగతం. రేపటి అంతవరకు స్వస్తి.